भगवते च वर्षीय च नमो रुद्राय च समृद्धने च नमो आर्याय च प्रथमाय च नमो आसेवचाय च नमः श्रीज्याय च सिद्ध्याय च नमो ऊर्माय च वस्याय च नमः स्तोत्राय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च मरीजाय च नमो मध्यमाय च गल्भाय च नमः जैन्याय च बुद्धिन्याय च नमः सोभ्याय च प्रतिसार्याय च नमो याम्याय च क्षेम्याय च नमो उर्याय च गल्याय च नमः श्लोक्याय च मनस्याय च नमो वन्याय च कक्षाय च नमः शिवाय च प्रतिशालाय च नमो आश्नेन च शारुधाय च नमः शूलाय च वन्दिये च नमो वर्धने च नमो बलविने च कवचने च नमः सूताय च सुतेनाय च नमो दुर्दुभ्याय च सान्याय च नमः दुष्टने च प्रविशे च नमः दूताय च प्रहिताय च नमो निषेधने च शुद्धिमते च नमः दीक्षिणे च विदे च नमः स्वायुधाय च सुतमने च नमः स्तुत्याय च प्रत्याय च नमः कात्याय च निव्याय च नमः सूर्याय च हस्याय च नमो नाद्याय च वैसन्ताय च नमः गोप्याय च वत्याय च नमः वर्षाय च नमः मेघ्याय च विद्युत्याय च नमः इत्याय च तस्याय च नमो वास्याय च रेशमाय च नमो वासव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अरुणाय च नमः शंकराय च भगवते च नमो उग्राय च भीमाय च नमो आग्रेवदाय च दूरेवदाय च नमो हंत्रिये च नमो आग्रेवदाय च दूरेवदाय च नमो हंत्रिये च अग्निये च नमो उक्षेपयोनिये च नमः स्थाम्राय च शंभवे च भवे च नमः शंकराय च महेश्वराय च नमः शिवाय च देवताय च नमः तीक्ष्याय च कुल्याय च नमः पार्याय च वर्याय च नमः प्रतनाय च श्रोत्रणाय च नमः आदर्याय च लध्याय च नमः शेषवाय च दैन्याय च नमः तीक्ष्याय च प्रहर्याय च नमः हिरण्याय च प्रबुद्ध्याय च नमः विकाकंसिलाय च धैर्याय च नमः प्रवत्ने च पुलस्ते च नमः भोग्याय च भुक्याय च नमः स्थार्याय च केश्याय च नमः कात्याय च प्रवदेशाय च नमो हृद्याय च नमः शिवसत्वाय च वागंसत्याय च रस्याय च नमः सक्षाय च हरित्याय च नमो लोप्याय च लोप्याय च नमः पद्याय च पद्मसत्याय च नमो पद्मनाय च विद्याय च नमः अत्रिरते